The third Stabakam, known as Vakshasthalavasthana Stabakam, has 26 slokams. After her manifestation from the Milky Ocean, Mahalakshmi chose Sriman Narayana as her lord in a Swayamvaram that took place on the banks of the Milky Ocean. She elected thereafter to reside permanently in the Vakshasthalam of her lord. One may wonder why she didn't elect to reside in her lord's eyes or in his Abhaya Hastam. The Shastrartham provided by Sri Venkatadri Kavi is that she chose to stay close to her Lord's heart to protect us, her children, from the anger of her Lord over the trespasses of his commands. She elected to stay at his Vakshasthalam for our hitam. She doesn't leave that abode even for a second to make sure that her Lord's anger is never directed against her children at any time. Shri Venkatadhvari Virachitam Shri Lakshmi Sahasram Vakshasthalavasthanasthapakah Shriman Venkatanathāryah Kavitarkikakesari Vedantācāryavaryo me Sannidhattam sada hrudi Shraye Seshachalamane Sharngino Hrudayangamam Anukampamivakampam Ambaham Ambujavasinim Shraye Seshachalamane Sharngino Hrudayangamam Anukampamivakampam Ambaham Ambujavasinim Kalyani Divya Karunadi Gunamburashe Kankshadhikabhyudayadayi Katakshaleshe Bhadraya Daitya Jidura Krutanityavase Bhaktistirena Manasa Bhavati Mupase Nalika Sambhava Bhavadi Surabhivandye Nana Vidha Kritakavangmaya Maulivedye Pathodhiputri Pativakshasi Nityahradye Bhanti Mananya Sharano Bhavatim Prapadye Shayyagriham Tava Pita Jagatam Niyantuh Bhrata Mrugankaitarah Punarangabhusha Vakshasya Mushya Varade Tvamavastita Tat Vallabhyamamba Bhavadiyam Bhratarvidorvasu Samruddhya Saheshu Padmeshu Aste Rametya Payashah Prashamaya Nunam Sodarya Kaustubha Shubha Vahababdhikanye Vakshastvama Vasasi Venkatanayakasya Bhagavatah Pratigo Hrudimasmabhut Samudayad Vrajineshu Janeshviti Avahita Jagadambahitayano Hrudayameva Hareradhitishtasi Panishailapatestvamindire Bhavasi pranasameti sampratam Amuna bhavati yatasvayam Hrudaye pranapade niveshita Uragadripaterurasthale Bhavati tadgalashankagarbhamuktaiः Shuchiharavaha surasravanti Salilairambasadhabhishityase tvam Kumari kshirabde कुसुमसुकुमाराङ्गी भवति। नवं पद्मं सद्मं रतिमरमणीयं विजहति। शरण्ये त्रातुं न शराकिनघनं कौस्तुभशिला कठोरं गाढोरश्रयसि कृपया कैटभरिपो। श्रीवत्साङ्कं चिरतरमुरः सीमगोष्ठं मुरारेः अध्यासीनामनगहरितो तारकान्त्याभिरामम्। कल्याणि त्वामतुलममृतं संश्रितानां दुहानाम् क्षीराम्भोदेः समुदितवतीं ब्रूमहे कामधेनुम्। विश्वातीतो जयति वृजिनः ह्रासदो वासुदेवः पद्मे तस्याप्युपरि महिमा भासते तावकीनः। क्षेत्रज्ञानां हृदयमनिशं कञ्जनाभोधिशेते तस्यापि त्वं हृदि हृततमो राजसे राजसेया। वीक्षन्ते ये वेङ्कटक्ष्माबृधिन्दोः सूरस्ताने शोभमानामिह त्वाम् दुग्धोदन्वत्पुत्रि दिव्यं पदं ते सूरस्तानं हन्तभित्वा विशन्ति। बलिवसुमुषः प्रहर्षात् उच्छोरस्थलमुपेत्य कमले त्वम् अस्माकमफतगानां हरसे चिरकालसञ्चितानर्थान्। शशिलेखा भवती च श्रीरब्धेर्निर्गते तयोराद्या धारयति कृष्णमन्तः कृष्णेनान्तस्तु धार्यते च रमा। वनमालया प्रमुषितां विश्वविभोर्भुजलतैकविटपन्तः कामपि कनकलतां त्वां कलशाकूपारकन्यके मन्ये। परमतुलसीतमनघे वनमालाप्तं सुलक्ष्मणाकलितम् कलयसि सद्रूपयुतं वक्षोदेशं हरेर्महारामम्। दृष्टात्मप्रतिबिम्बकेषु मनिषु द्रागिन्दिरेमास्मभूत् अन्तस्तेष्वबलान्तरस्थितिधिया कोपस्तवेत्यच्युतः। शङ्कोन्मेषकथापथातिपतितं सन्त्यक्तरत्नान्तरः तं त्वत्सोदरमेव कौस्तुभमणिं धत्ते भुजाभ्यन्तरे। सन्नेहपूर्तिरुदितत्रिदशोपजीवी दीपो हरेरुरसि देवि तवेष्ठगेहे। अस्माकमन्तरतमः प्रशमस्य मुक्तेः मार्गं प्रकाशयतु कौस्तुभरत्नदीपः। सरसिजनिलयापि वैभवेन स्फुरसि निरेनसि मानसे मुनीनाम्। उरसि मुररिपोरुपोढहारे शिरसि च देवि गिरां पुरातनीनाम्। शुभश्रीवत्साङ्कं शुचिरुचिरहारं मुररिपोः। तमालाभं वक्षस्तरलवनमालासुरभिलम् परिष्कुर्वाणां त्वां भवजलधिशोषाय कलये जगन्मातः प्रातस्तनजलजदायादवदनाम् प्राचीनवक्परिषदां परतत्त्वचिन्ताम् व्यालेन्द्रभूधरपतिर्व्यपनेतु कामः कान्तो बिभर्ति भवतीं कलशाब्धिकन्ये घोषाविशेषमिव देवि भुजन्तराले। स्वभावादुन्मीलद्वकुलसुमनः कोमलतनोः तव क्लेशाशङ्काकुलितहृदयेनापि हरिणा त्वदाक्रान्ते हन्तव्युदसितुमुरस्यम्बपुलका न शक्यन्ते पद्मे न खलु सुलभः कण्टकजयः। निरत्ययं नीलमहो निधानम् कान्तं मुकुन्दाभिदमिन्दिरे त्वम् निरञ्जनैरेव जनैर्गृहीतम् वीक्ष्य स्थिता वक्षसि रक्षितुं किम्। जननि पुष्यसि तामरसम्पदम् वितनुषे च न तामरसम्पदम् परमुरस्फुरणप्रतिरोधिनः परमुरस्फुरणं नयसेद्भुतम्। यदि नाम विष्णुवक्षः क्षणमत्यक्षः क्षमा मयि रमे त्वम् आगस्त्विनस्तदारो नैवारक्षिष्यधुक्ष्मलो नाथः। हृदये कमलदलाक्षी त्वत्पदलाक्षीय लक्ष्म भवतीं च ददधूक्ष्मलोऽपि कृष्णोऽप्यधिकारुण्यं वहत्य हि गिरीशः। इति श्रीमद्वेङ्कटाध्वरि विरचिते श्रीलक्ष्मीसहस्रे वक्षस्थलावस्थानस्तबकः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।